बोल श्री वल्लभाधीश की जय गुसाईजी परम दयाल की जय श्याम सुंदर श्री यमुने महारानी की जय आनन्दाय नमः परमानन्दाय नमः श्रीकृष्णाय नमः कृपानिधये नमः देवोद्वारप्रयत्नात्मने नमः स्मृतिमात्रार्तिनाशनाय नमः श्री भागवत प्रकाशन श्रीभागवद्गुढार्थप्रकाशनपरायणाय नमः स्थापकाय नमः वेदपारगाय नमः मायावादनिराकर्त्रे नमः सर्ववादनिरासकृते नमः भक्तिमार्गाब्जमार्ताण्डाय नमः स्त्रीसुदाधूतिक्षमाय नमः अङ्गीकृतेव गोपीश्वल्लभीकृतमानवाय नमः अङ्गीकृतौ समार्यदाय नमः महाकारुणिकाय नमः विभवे नमः अदेक्षाय नमः मोहोदारचरित्रवते नमः प्राकृतान्नुकृतिव्याजमोहितासूरमानुषाय नमः वैश्वान्नराय नमः वल्लभाख्याय नमः शद्रुपाय नमः सतां हितकृते नमः जनशिक्षाकृते कृष्णभक्तिकृते नमः निखिले सटदाय नमः सर्वलक्षणसम्पन्नाय नमः श्रीकृष्णाज्ञानदाय नमः गुरवे नमः स्वानन्द तु निन्दलाय नमः पद्मदलायद्विलोचनाय नमः कृपाद्रगवृष्टिसंहृष्टदासदासप्रियाय नमः पतये नमः रोषत्कृपात् रोषत्कृपात्समर्पतुष्टभक्तविषे नमः भक्तसेविताय भक्त नमः सुखसेव्याय नमः दुरारादयाय नमः दुर्लभान्ध्रीसरोरुहाय नमः उग्रप्रतापाय नमः से सेवकाय नमः श्रीभागवत् नमः विग्रहाय नमः सान्निध्यमात्रदत् श्रीकृष्णप्रेम्णे नमः विमुक्तिदाय नमः रासलीलैकतात्पर्य नमः कृपयैतत्कथाप्रदाय नमः वीरहानुभवे कार्त्सर्वत्यागोपदेशकाय नमः भत्यचारोपदेशटे नमः कर्ममार्गप्रवर्तकाय नमः यागादौ भक्तिमार्गसाधन्तोपदेशकाय नमः पूर्णानन्दाय नमः पूर्णकामाय नमः वाक्पतये नमः विबुधेश्वराय नमः कृष्णनाम सहस्रस्य वक्त्रे नमः भक्तपरायणाय नमः भक्त्यचारोपदेशार्थनान् वाक्यनिरूपदाय नमः स्वार्थो जीषताखिल्प्राणप्रियाय नमः तादृशवेष्टिताय नमः स्वदा सार्थकृताशेषसाधनाय नमः सर्वशक्तिदृशे नमः भूविभक्तिप्रचारैककृतिश्वान्वयकृते नमः पित्रे नमः स्ववंशे स्थापितासे स्वमहात्मयाय नमः स्मयापहाय नमः पतिव्रतापतये नमः पारलौकिके हिकदानकृते नमः निगूढहृदयाय नमः अनन्यभक्ते सुज्ञापिताशयाय नमः उपासनादिमार्गातिमुग्धमोहनिवारकाय नमः भक्तिमार्गे शर्वमार्गवेलक्षण्यानुभूतिकृते नमः पृथक् शरन्मार्गोपदेशडे नमः श्रीकृष्णहार्दविदे नमः प्रतिक्षणि निकुञ्जस्थिलारस्सुपूरिताय नमः तत्कथाक्षिप्तचित्ताय तद नमः तद्विस्मृतान्याय नमः ब्रजप्रियाय नमः प्रियव्रस्थितये नमः पुष्टिलीलाकत्रे नमः रहप्रियाय नमः भक्तेच्छापूरिकाय नमः सर्वज्ञातलीलाय नमः अतिमोहनाय नमः शर्वासक्ताय नमः भक्तमात्रासक्ताय नमः पतितपावनै नमः स्वयशोगान्संहष्टहृदयां भोजविष्टाय नमः यशः पीयूष्लहरिप्लावतान्यरसाय नमः पराय नमः मृते नमः स्थिन्त्युत्साहाय नमः तल्लीलाप्रेमपूरिताय नमः यज्ञभोक्त्रे नमः यज्ञकर्त्रे नमः चतुर्वर्गविशारदाय नमः सत्यप्रतिघ्नाय नमः त्रिगुणातिताय नमः नयविशारदाय नमः स्वकीर्तिवर्धिनाय नमः तत्त्वसूत्रभाष्यप्रदर्शकाय नमः मायावादख्यतुलाग्निये नमः ब्रह्मवादनिरूपकाय नमः अप्राकृत्खिलाकल्पभूषिताय नमः सहजस्मिताय नमः त्रिलोकिभूषणाय नमः भूमिभाग्याय नमः सहजसुन्दराय नमः अशेषभक्तसम्प्रार्थ्यचरणाब्जरजोधनाय नमः इति श्री पाठः बोले श्री वल्लभाधीश की जय गुसाई जी परम दयाल की जय श्याम सुन्दर श्रियमने महाराणि की जय